एतानि मन्त्ररत्नानि कलशे प्रक्षिपाम्यहं पुष्पाण्यादाय ओम जीवनं सर्वजीवानां सकलोपचारार्थे गंधाक्षरस्वाणी समर्पयामि। 3 चमची जल पधराव श्रीफળ ઉપર વાજન સાધિષ્ઠાત્રે વરુણાય નમઃ પાદ્યમ અરેઘ્યમ આચમનમ સ્નાનિયોદકમ સમર્પયામિ। એને ચંદનનો ચાંદલો શ્રીફળને કરી દો, ચોખા ચડાવો। વાજન સાધિષ્ઠાત્રે ભગવતે વરુણાય નમઃ ગંધમ સમર્પયામિ। વરુણાય નમઃ અક્ષતાન સમર્પયામિ। પુષ્પાણ્યર્પયામિ। પૂજા પૂજ ચડાવવાનો। ओम अहिरिव भोगैः प्रजेति बाहुञ्जाया हेतिं परिबाधमानः हस्तग्नो विश्ववयुनानि विद्वान् पुमान् भौमान् दोषं परिपातो विश्वतः सकलसौभाग्यपरिमलद्रव्याणि समर्पयामि। भाई अगर प्रसाद से भगवान हो बीजो आवी हो तो नहीं देजो, पेटा हो ड्राई फ्रूट हो फ्रूट हो XYZ બંને ભગવાન દેહો અર્જુન એમનો નંબર મૂક્યો છે નામ આ લખેલું હા નંબર તમારો નામ દીધા ઓમ દીર્ઘાના ગાનદ્યોગિરે સ્ત્રી વિશ્વદાની ચ તેનાય પ્રમાણેન પુણ્ય પુણ્યાહં દીર્ઘમાયુરસ્તુ। દીર્ઘાના ગાનદ્યોગિરે સ્ત્રી વિશ્વદાની ચ तेनायु प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। पुनः दीर्घानागानद्योगिरयस्त्रीणि विषपदानि च तेनायु प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। ते मङ्गलानि भवगिनतोऽस्मि दिवाकर गगनमल्लान्तरत भास्कराय नमः गन्धाक्षतुस्मैः सम्पूजयामि। चमचीमा पाणी राखो। हरिघ्यं कृत्वा हरिमादित्यस्य नमस्काराणि कुर्वन्ति दिने दिने। बोलवानुं तमारे ब्रह्म स्वरूपिणे सवित्रे सूर्य नारायणाय नमः इदं अर्घ्यं दत्तं नमः मूकी दो। चमचीमां पाणी राखो। भगवतः पूजा क्रमधिकारार्थं देहन्यासांश्च करिष्ये। चमची पाछी मूकी दो। आ रीतना अर्जुन भी करवानुं। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानय स्वाहा। अंगुष्ठाभ्यां नमः पहली आंगળી पर ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानय स्वाहा। तन्नीभ्यां नमः मोटी आंगળી पर ओम श्री ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानय स्वाहा। मध्यमाभ्यां नमः चांदलो थोड़ू चढ़ावी तो बोलो दान दिन दुंदुर जड़े हे पत्नी वाम बिम बम भगदेश्वरी क्रां क्रीं क्रूं कालिका देवे शां शिं शुमेश्वर करो होम होम ओंकार रूपिण्ये जम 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 जमनादिनी ब्राह्म ह्रीं ह्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अंकंचंटं बम यम शं भीं धूम ऐं भीं हं शं धिजाग्रं त्रोटय त्रोटय देव गुरु गुरु स्वाहा। पां पीं ओं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सूं सप्तशती देव्या। भगवान नजीक लो मंत्र सिद्धि नहीं आगे
ઈટલી પાછળ ફૂલ મૂકી દો ટેકે. विलेपनं सुरश्रेष्ठा चन्दनं प्रतिगृह्यता खड्गचक्रगदेषु चापपरिघाञ्छूलं वसुन्तीं शिरा शङ्खं सन्ददतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां वामस्तौत्सविते हरौ कमलजौ हन्तो मधुं कैटभाम् युवाश्वासाः परिवेतागा संशयान् भवति जायमानः तन्धीरासः सर्वभूषादिके सौम्ये लोकलज्जा निवारिणे मयोपपादिते तुभ्यं वाससे प्रतिगृह्यताम् ચાલુ જ છે પાઇપ વાળું આવે નીડલ લાઈટ વાળું અલગ છે ને બધા ભેગા લઈ ફોન મારો ઓમ મહાલક્ષ્મી નમો નમઃ ઓમ વિષ્ણુ પ્રિય